संस्कृत भाषा शिक्षण में आप सबका स्वागत है। पिछले पाठ में हमने द्वितीया विभक्ति का अभ्यास किया। इस पाठ के आरंभ में हम द्वितीया विभक्ति का कुछ और अभ्यास करके आगे बढ़ेंगे। वयम् आरंभे पूर्वतन पाठस्य किंचित स्मरणं कुर्मः। अत्र बहूनि वस्तूनि सन्ति। करदीपः अस्ति। अहं करदीपं स्वीकरोमि। अहम् उपनेत्रं स्वीकरोमि। अहम् उपनेत्रं ददामि। स्वीकरोतु। बहु समीचीनम्। अहं करदीपं ददामि। एवमेव वाक्यं वदामः। अहं पुस्तकं ददामि। अहं धनं ददामि। अहं पत्रं ददामि। तथा वाक्यानि वदामः। इदानीं भवन्तः एकम् एकं वाक्यं वदन्ति वा? किं किं ददति? वदन्तु। अहं फलं ददामि। भवती फलं ददाति? उत्तमम्। अहं वदतु। लेखनीं ददामि। वदतु। अहं पत्रं ददामि। उत्तमम्। अहं वस्त्रं ददामि। समीचीनम्। नेत्रं ददाति। नेत्रदानं करोति। बहु उत्तमं। समीचीनम्। अहं कङ्कणं ददामि। कङ्कणम्। उत्तमम्। अहं फलं ददामि। बहु समीचीनम्। कृपया उपनेत्रं ददातु। धन्यवादः। कृपया करदीपं ददातु। धन्यवादः। कृपया ददातु। वयं यदा किमपि प्रार्थनां कुर्मः कृपया ददातु वदामः। किं वाक्यं वदामः? कृपया ददातु। बहु समीचीनं। वयम् इदानीम् एकम् अभ्यासं कुर्मः। मम समीपे बहूनि वस्तूनि सन्ति। अहम् एकम् एकं वस्तु दर्शयामि। उदाहरणं करदीपः। सर्वे कृपया करदीपं ददातु वदन्तु। करदीपः। कृपया करदीपं ददातु। उत्तमम्। दन्तकूर्चः। कृपया दन्तकूर्चं ददातु। चमसः। कृपया चमसं ददातु। कङ्कतम्। कृपया कङ्कतं ददातु। सङ्गणकम्। सङ्गणकम् वदन्तु। कृपया सङ्गणकं ददातु। ध्वनिमुद्रिका। कृपया ध्वनिमुद्रिकां ददातु। सान्द्रमुद्रिका। कृपया सान्द्रमुद्रिकां ददातु। CD-ROM इत्यर्थे सान्द्रमुद्रिका इति वदामः। पुनः वदन्तु। कृपया सान्द्रमुद्रिकां ददातु। कर्तरी। कृपया कर्तरीं ददातु। पत्रिका। कृपया पत्रिकां ददातु। लेखनी। कृपया लेखनीं ददातु। जब हम किसी वस्तु को किसी से मांगना चाहते हैं तब हम कहते हैं कृपया ददातु। अभी आपने सीखा कि जिस वस्तु को मांगा जाता है उसकी द्वितीया विभक्ति होती है। अकारांत, आकारांत तथा ईकारांत शब्दों के द्वितीया विभक्ति रूप में अम जोड़ा जाता है। वयम् इदानीम् अन्यमेकम् अभ्यासं कुर्मः। भवतः नाम किम्? मम नाम मयूरः। मयूरः। उत्तमम्। अहम् एकं वाक्यं लिखामि। मयूरः पठति। मयूरः पठति। मयूरः किं किं पठति? भवन्तः वदन्तु। वदन्तु। का वदति? भवती वदतु। मयूरः पत्रिकां पठति। उत्तमम्।
मयूरः पद्यं पठति। उत्तमम्। मयूरः समाचारपत्रं पठति। उत्तमम्। मयूरः भगवद्गीतां पठति। कः वदति? मयूरः पुस्तकं पठति। मयूरः वेदं वदति। पठति। एकक्षणं। मयूरः वेदं पठति। वदतु। मयूरः वाक्यं पठति। उत्तमम्। मयूरः पाठ्यपुस्तकं पठति। मयूरः बृहत् वाक्यं पठति। समीचीनम्। इदानीम् अन्यत् वाक्यं वदामि। अहम् अन्नं खादामि। अहं फलं खादामि। भवन्तः किं किं खादन्ति वदन्ति वा? भवती वदतु। अहं पायसं खादामि। उत्तमम्। अहम् आम्रफलं खादामि। अहं मोदकं खादामि। मोदकम्। उत्तमम्। अहं चाकलेहं खादामि। चाकलेहः। वदतु। अहं चाकलेहं खादामि। उत्तमम्। अहं ऐस् क्रीम् खादामि। पयोहिमम्। वदतु। अहं पयोहिमं खादामि। बहु समीचीनम्। अहं फलं खादामि। उत्तमम्। जब हमारे घर कोई अतिथि आते हैं तो हम संस्कृत में उनका स्वागत कैसे करते हैं, यह आपको प्रत्यक्ष उदाहरण स्वरूप दिखाएंगे। भवत्याः नाम किम्? मम नाम अहल्या। अहल्या। चिन्तयन्तु, अहल्या मम अतिथिः अस्ति। सा मम गृहम् आगच्छति। अहं कथं तया सह सम्भाषणं करोमि इति भवन्तः शृण्वन्तु। आगच्छतु। ओ, आगच्छतु आगच्छतु। उपविशतु। कुशलं वा? आम्, सर्वं कुशलम्। गृहे सर्वं कुशलम्? आम्, सर्वं कुशलम्। अत्रमपि कुशलम्। आम्, अत्रापि सर्वं कुशलं। माता कुशलिनी अस्ति? आम्, कुशलिनी। भवत्याः अनुजः विद्यालयं गच्छति? आम्, गच्छति। किञ्चित् पानीयं ददामि। मास्तु भो। सङ्कोचः मास्तु, किञ्चित् स्वीकरोतु। किञ्चित्। किं ददामि पानीयं? किमपि। चायं ददामि? आम्। अस्तु, स्वीकरोतु। उष्णमस्ति? सम्यक् अस्ति? सम्यक् अस्ति। किञ्चित् शर्करा आवश्यकी? किमपि न आवश्यकम्। सावधानं स्वीकरोतु। कः विशेषः? मम गृहे श्वः पूजा अस्ति। ओ, भगिनी नास्ति वा? सा विद्यालयं गतवती अस्ति। आम्। कस्मिन् समये पूजा? 9:30 9:30 5:30? 5:30 5:30। सर्वे आगच्छन्तु। आगच्छामः। नमस्कारः। नमो नमः। पुनर्मिलामः। पुनर्मिलामः। अतिथिः यदा गृहम् आगच्छति कथं सम्भाषणं करणीयम् इति वयम् इदानीं दृष्टवन्तः। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। अत्र गणद्वयम् अस्ति। एषः गणः अतिथिः, एषः गणः गृहस्थः। अतिथिः गृहम् आगच्छति। तदा किं सम्भाषणं भवति इति अहमेव वदामि। द्वयोः सम्भाषणम्। अहम् एवं करोमि चेत् एषः गणः वदति, एवं करोमि चेत् एषः गणः वदति। मम वाक्यं पुनः उच्चारणीयम्। वदन्ति वा? भवत्यः तत्र पश्यन्तु, वदन्तु। आगच्छतु आगच्छतु। आगच्छतु आगच्छतु। धन्यवादः। उपविशतु। उपविशतु। कुशलं वा? कुशलं वा? आम्, कुशलम्। कः विशेषः? कः विशेषः? विशेषः कोऽपि नास्ति। गृहे सर्वं कुशलम्? गृहे सर्वं कुशलम्? आम्, कुशलम्। पिता कार्यालयं गतवान्? पिता कार्यालयं गतवान्? आम्, गतवान्। अनुजस्य परीक्षा समाप्ता? अनुजस्य परीक्षा समाप्ता? आम्, समाप्ता। ओ, विस्मृतवान्। ओ, विस्मृतवान्। पानीयं किं स्वीकरोति? पानीयं किं स्वीकरोति? किमपि मास्तु। सङ्कोचः मास्तु। सङ्कोचः मास्तु। किञ्चित् स्वीकरोतु भोः। किञ्चित् स्वीकरोतु भोः। किञ्चित् ददातु। किं ददामि? किं ददामि? फलरसं ददातु। अस्तु, ददामि। अस्तु, ददामि। अन्यः विशेषः कः? कोऽपि नास्ति। कोऽपि नास्ति। अस्तु, अहं गच्छामि।
किञ्चित् कालं तिष्ठतु। किञ्चित् कालं तिष्ठतु। न गच्छामि। अस्तु, धन्यवादः। अस्तु, धन्यवादः। धन्यवादः। इदानीम् अन्यम् अभ्यासं कुर्मः। आसन्दः। आसन्दः अत्र अस्ति। आसन्दः मम पुरतः अस्ति। उत्पीठिका पृष्ठतः अस्ति। आसन्दः पुरतः अस्ति, उत्पीठिका पृष्ठतः अस्ति। आसन्दः कुत्र अस्ति? आसन्दः पुरतः अस्ति। उत्पीठिका कुत्र अस्ति? उत्पीठिका पृष्ठतः अस्ति। सङ्गणकं पुरतः अस्ति, कूपी पृष्ठतः अस्ति। सङ्गणकं कुत्र अस्ति? सङ्गणकं पुरतः अस्ति। कूपी कुत्र अस्ति? कूपी पृष्ठतः अस्ति। भवतः नाम किम्? मम नाम हेमन्त। भवतः नाम किम्? मम नाम वरुणः। हेमन्तः वरुणस्य पुरतः अस्ति। हेमन्तः कुत्र अस्ति? हेमन्तः वरुणस्य पुरतः अस्ति। भवतः नाम किम्? मम नाम दिलीपः। दिलीपः वरुणस्य पृष्ठतः अस्ति। दिलीपः कुत्र अस्ति? दिलीपः वरुणस्य पृष्ठतः अस्ति। भवत्याः नाम किम्? मम नाम प्रिया। भवत्याः नाम किम्? मम नाम मेघा। प्रिया मेघायाः पुरतः अस्ति। प्रिया मेघायाः पुरतः अस्ति। प्रिया कुत्र अस्ति? प्रिया मेघायाः पुरतः अस्ति। भवत्याः नाम किम्? मम नाम अहल्या। अहल्या मेघायाः पृष्ठतः अस्ति। अहल्या कुत्र अस्ति? अहल्या मेघायाः पृष्ठतः अस्ति। भवतः नाम किम्? मम नाम विजयः। विजया। विजया पुरतः आगच्छतु। न पृष्ठतः गच्छतु। विजयः पृष्ठतः गच्छति। विजयः कुत्र गच्छति? विजयः पृष्ठतः गच्छति। भवत्याः नाम किम्? मम नाम अर्चना। भवत्याः नाम किम्? मम नाम माधुरी। अर्चना पुरतः आगच्छतु। माधुरी पृष्ठतः गच्छतु। उपविशतु। अहं पुरतः उपविशामि। ओ भवती